नमस्कार रविवार विशेष मध्य श्रवण करता आहत मल्लारी स्तोत्र ओम प्रणव ब्रह्म उमकारा तो महेश्वरा मणिमल्लमहादैत्यसंहर्ता भुवनेश्वरः देवादिदेव ओङ्कार सन्तप्तामर्तापः गणकुटियुताकान्तो भक्तर्चितमणिप्रभो प्रीतात्मा प्रतिता प्राणमूर्जिता सत्यसेवकः मार्तण्डभैरवो देवो गङ्गामालसिकाप्रिया गुणग्रामान्विता श्रीमान् जयवान् प्रमथाग्रणिः दीनानाथप्रतिकाशा स्वयं भूरजरामरः अखण्डितप्रीतमनामल्लः सत्यसङ्गरः आनन्दरूपपरमपरमाश्चर्यकृद्गुरुः अजितो विश्वसञ्जेता समराङ्गणदुर्जयः खण्डिताखिला विघ्नोगा परमार्थप्रतापवान् अमोघवेद्या सर्वज्ञा शरण्या सर्वदैवतम् अनङ्गविजयीजायाञ्जनत्राताभयापह महाहिवलयो धाता चन्द्रमार्तण्डकुण्डलः हरोडमुरुडाङ्कारी त्रिशूली खड्गपात्रवान् मणियुद्धमहाविष्टो मुण्डमाला विराजितः खण्डेन्दुशेखरस्राक्षो महामुकुटमण्डितः वसन्तकेलिदुर्धशा शिखि पीचिखामणिः गङ्गामालसिका पञ्च गङ्गामालसिकापतिः तुरङ्गमसमारूढो लिङ्गद्वयकृताकृतिः ऋषिदेवगणाकीणा पिशाच बलिपालकः सूर्यकोटिप्रतिकाशश्चन्द्रकोटिसमप्रभः कष्टसिद्धसमायुक्ता सुरश्रेष्ठा सुखार्णवः